नमस्सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अद्य 25 अन्तिमः च पाठः। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वर्गस्य प्रारम्भे रघुवंशस्य 12 सर्गस्य अन्ते विद्यमानान् चतुरः श्लोकान् पठामः। मरुतां पश्यतां तस्य शिरांसि पतितान्यपि मनोनातिविशश्वास पुनः सन्धानशङ्किनाम् अथ मदगुरुपक्षैर्लोकपालद्विपानाम् अनुगतमलिवृन्दैर्गण्डभित्तिर्विहाय उपनतमणिबन्धे मूर्ध्नि पौलस्त्य शत्रोः सुरभिसुरविमुक्तं पुष्पवर्षं पपात यन्ता हरेः सपदि संहृतकार्मुकर्जम् आपृच्छ राघवमनुष्ठितदेव कार्यम् नामाङ्करावणशराङ्कितकेतुयष्टिम् ऊर्ध्वम् रथम् हरिसहस्रयुजम् निनाय रघुपतिरपि जातवेदो विशुद्धाम् प्रगृह्य प्रियाम् प्रियसुहृदि सङ्गमय्य श्रियम् वैरिणः रविसुतसहितेन तेनानुयातः स सौमित्रिणा भुजविजितविमानरत्नाधिरूढः प्रतस्थे पुरीम्। पूर्वस्मिन् वर्गे अस्माभिः रावणस्य वधः जातः, परन्तु तत्र एतं युद्धं पश्यन्तः देवाः अस्मिन् विषये सम्पूर्णरूपेण विश्वासं नैव अकुर्वन् इति श्लोकः दृष्टः आसीत्। इदानीम् अग्रे केवलं त्रयः श्लोकाः 102, 103, 104 एते अवशिष्टाः सन्ति। यथा भवद्भिः द्रष्टुं शक्यते एते त्रयः अपि श्लोकाः भिन्नेषु छन्दस्सु निबद्धाः वर्तन्ते। तत्र अस्यैव उपक्रमस्य प्रथमे पाठे महाकाव्यस्य लक्षणानि यानि अस्माभिः दृष्टानि आसन्, तत्र एकं लक्षणम् अस्माभिः इदं दृष्टमासीत् यत् प्रत्येकस्मिन् सर्गे प्रारम्भिकाः सर्वेपि श्लोकाः एकस्मिन् एव वृत्ते एकस्मिन् एव छन्दसि निबद्धाः सन्ति, परन्तु सर्गस्य अन्ते विद्यमानाः श्लोकाः कस्मिंश्चित् अन्यस्मिन् छन्दसि अपि भवितुम् अर्हन्ति। एकवृत्तमयैः पद्यैः सर्गान्ते अन्यवृत्तकैः इति तत्र वाक्यम् आसीत्। एतम् एव नियमम् अनुसृत्य अत्र अस्मिन् 12 सर्गे विद्यमानाः प्रारम्भिकाः शताधिकाः श्लोकाः अनुष्टुप् छन्दसि आसन्। इदानीं सर्गस्य अन्ते विद्यमानाः त्रयः श्लोकाः अन्यस्मिन् कस्मिंश्चित् वृत्ते सन्ति। तत्र विद्यमानः 2,000तमः श्लोकः मालिनी इत्याख्ये छन्दसि वर्तते। 3,000तमः श्लोकः वसन्ततिलका इत्यस्मिन् छन्दसि वर्तते। तथा च सर्गान्ते विद्यमानः 4,100तमः श्लोकः नाराचः इत्यस्मिन् कस्मिंश्चित् वृत्ते वर्तते। पश्यामः एतेषां त्रयाणाम् अद्य क्रमेण अध्ययनं कुर्मः। रघुवंशस्य 12 सर्गस्य 2,100तमः श्लोकः। सामान्यरूपेण मया श्लोकस्य गानं क्रियते, परन्तु अत्र सर्गस्य अन्ते विद्यमानाः त्रयः श्लोकाः भिन्नरूपेण उपस्थापिताः वर्तन्ते। अतः भवत्सु कश्चन, if anybody of you is interested, you can unmute and sing it and then we will start the discussion. अथ मदगुरुपक्षैर्लोकपालद्विपानाम् अनुगतमलिवृन्दैर्गण्डभित्तिर्विहाय उपनतमणिबन्धे मूर्ध्नि पौलस्त्य शत्रोः सुरभिसुरविमुक्तं पुष्पवर्षं पपात। उत्तमं, धन्यवादः। अनेन प्रकारेण अयं श्लोकः मालिनी इत्यस्मिन् वृत्ते वर्तते। अत्र श्लोकस्य आशयः कः इति चेत् आकाशे एतं युद्धं सर्वं पश्यन्तः देवाः रावणः इदानीं मृतः, रामेण युद्धं जितम् इति दृष्ट्वा रामस्य उपरि पुष्पवर्षम् इत्युक्ते पुष्पाणां वृष्टिं कृतवन्तः इत्येव आशयः। परन्तु कालिदासेन तस्य पुष्पवर्षणस्य वर्णनं यथा सुन्दररूपेण कृतमस्ति, so this shloka is full of
imagination, observation, pratibha, all these things you can see over here. Pashyamaha, adau padachhedaha, अथ मदगुरुपक्षैः समस्तपदमस्ति, लोकपालद्वीपानां समस्तपदमस्ति, अनुगतम् अलिवृन्दैः, श्लोके मलिवृन्दैः इति अस्ति परन्तु तादृशं नास्ति, अनुगतम् अलिवृन्दैः गण्डभित्तीः विहाय उपनतमणिबन्धे मूर्ध्नि पौलस्य शत्रोः सुरभि सुरविमुक्तं पुष्पवर्षं पपात। किं क्रियापदं? पपात। श्लोकस्य अन्ते विद्यते अथ इति शब्दमपि स्वीकुर्मः। अथ इत्युक्ते तदनन्तरं, रावणस्य वधात् अनन्तरम् अथ पपात। पपात इत्युक्ते अपतत्, पत इति धातोः लिट्लकारस्य रूपमस्ति, पपात अपतत्। किं पपात? तत्रैव शब्दः अस्ति, पुष्पवर्षं पपात। देवाः पुष्पवृष्टिं कृतवन्तः इति नोक्तं, पुष्पवृष्टिः अभवत्, अपतत्, अकर्मकः धातुः अस्ति। पुष्पवर्षं पपात, पुष्पाणि अपतं, पुष्पाणां वर्षं, पुष्पम् इत्युक्ते कुसुमं, वर्षम् इत्युक्ते वृष्टिः वर्षणं, पुष्पवृष्टिः अभवत् इति आशयः। कीदृशं पुष्पवर्षं? तत्र प्रारम्भे विशेषणद्वयं तत्रैव तस्मिन्नेव पादे उक्तमस्ति, सुरभिपुष्पवर्षं, सुरविमुक्तं पुष्पवर्षं। सुरभि इत्युक्ते सुगन्धी, इकारान्त नपुंसकलिङ्गशब्दः, यस्य उत्कृष्टः गन्धः वर्तते तत् सुरभि। तथा च सुरविमुक्तं, सुरैः विमुक्तं, देवैः अर्पितम्। अतः रावणः मृतः इति दृष्ट्वा देवाः रामस्य उपरि सुगन्धिनां पुष्पाणां वर्षणम् अकुर्वन्। अतः देवैः विमुक्तं तथा च सुगन्धी सुरभि पुष्पवर्षम् अपतत् इति आशयः। कुत्र अपतत्? तत्र अर्थे मया रामस्य उपरि इति निर्दिष्टमस्ति, परन्तु सः निर्देशः तत्र श्लोके अपि वर्तते, मूर्ध्नि पौलस्य शत्रोः. So we are going in the reverse manner. We saw pushpavarsham papat, surabhi suravimuktam pushpavarsham papat. Kutra papat? मूर्ध्नि पौलस्य शत्रोः. पौलस्य शत्रुः, पौलस्त्यः इत्युक्ते रावणः, शत्रुः इत्युक्ते रिपुः अरिः, पौलस्त्यस्य शत्रुः, रावणस्य शत्रुः रामः, तस्य मूर्ध्नि, तस्य मस्तके, मूर्धन् इति नकारान्त पुल्लिङ्ग शब्दः अस्ति, मूर्धा मूर्धानौ मूर्धाना, राजा राजानौ राजानः, तादृशं तस्य सप्तमी एकवचनं मूर्ध्नि, मस्तके। कस्य मस्तके? पौलस्य शत्रोः इत्युक्ते रावणस्य रिपोः इत्युक्ते रामस्य मस्तके। अतः रामस्य मस्तके सुगन्धीनां पुष्पाणां वर्षणम् अभवत् इति आशयः। पौलस्य शत्रोः मूर्ध्नि सुरभिसुरविमुक्तं पुष्पवर्षं पपात। इतोपि एकः शब्दः अत्र सप्तमी विभक्तौ विद्यते, उपनतमणिबन्धे मूर्ध्नि। मूर्धा इति शब्दस्य इदं विशेषणं। कीदृशं मस्तकम्? उपनतमणिबन्धं। कः अर्थः? उपनत इत्युक्ते समीपे आगतम्, आसन्नम्। उप इति उपसर्गः, इट शुड बी फुल प, नॉट हाफ प। उप इति उपसर्गः, नम इति धातुः, तस्य क्त प्रत्ययान्तरूपं, समीपे आगतः। कः समीपे आगतः? मणिबन्धः। मणिः इत्युक्ते राज्याभिषेकस्य चूडामणिः. When that coronation happens, a crown with a specific jewel is put on the head. अतः मणिः इत्युक्ते राज्याभिषेकस्य मणिः, तेन कृतः बन्धः, नो चेत् तस्य बन्धः। राज्याभिषेकसमये मणियुक्तः राजमुकुटः शिरसि संस्थाप्यते। मस्तकस्य समीपे तस्य मणेः स्थापनं भवति, तस्य मणेः बन्धनं भवति. See how beautifully he has explained just the word mastaka. कीदृशं मस्तकं? तादृशं मस्तकं यस्य अभिषेकः,
समीपे आगतः अस्ति। उपनतः मणिबन्धः यस्य सः, बहुव्रीहि समासः अस्ति। उपनतः मणिबन्धः यस्य सः उपनतमणिबन्धः मूर्धा, तद्मस्तकं यस्य मणिबन्धः इत्युक्ते तस्य राज्याभिषेकः समीपः आगतः अस्ति, तस्मिन् मस्तके पुष्पवृष्टिः अभवत्. So the entire second line, पौलस्त्य शत्रोः उपनतमणिबन्धे मूर्ध्नि सुरभिसुरविमुक्तं पुष्पवर्षं पपात. There is also another aspect over here, very beautiful. उपनतमणिबन्धः इति किमर्थम् उक्तम्? इदानीं रामः अग्रे सीतया सह अयोध्यां प्रत्यागमिष्यति, तदनन्तरं तस्य राज्याभिषेकः भविष्यति इति शुभसूचना अनेन दीयते। किञ्च अग्रिमे सर्गे कः विषयः प्रतिपाद्यते तस्य विषयस्य अपि अत्र लघुनिर्देशः कृतः अस्ति. So this is yet another lakshanam of Mahakavyam. प्रथमे वर्गे अस्माभिः दृष्टं सर्गान्ते भाविसर्गस्य कथायाः सूचनं भवेत्. अतः अग्रिमसर्गे का कथा भविष्यति? रामस्य राज्याभिषेकः इदानीम् अचिराद् एव भविष्यति, तस्य इदं सूचनम् अस्ति. So this entire second line, in two different ways that सूचना is done. First, मूर्ध्नि इत्यस्य विशेषणरूपेण उपनतमणिबन्धः इति शब्दः प्रयुक्तः अस्ति. अनेन किं सूच्यते? राज्याभिषेकः भविष्यति. But this is a direct indication. There is yet another indirect indication in the same line. Pushpavarsham papata. What happens during the Rajyabhisheka? The flowers fall on that particular person who is being coronated. So Pushpavarshanam patanam iti api bhavisargasya kathayaha सूचनम् अस्ति. So in the second line, Kalidasa describes the Murdha as Upanata Manibandha Murdha. He also describes Pushpavarsha Patanam. Both of these indicate the Agrima Sargasya Katha. अनेन प्रकारेण अत्र द्वितीयायाः पङ्क्तेः अर्थः अस्माभिः दृष्टः. इदानीं प्रथमां पङ्क्तिं पश्यामः. Phenomenal thinking or imagination you can see in the first line. अथ मदगुरुपक्षैः लोकपालद्वीपानां गण्डभित्तिः विहाय अलिवृन्दैः अनुगतम्. So that middle word, it's hidden in the sandhi, you might not be able to see it very clearly, but dvipanam anugatam, that anugatam links to the pushpavarsham. So kidrusham idam pushpavarsham anugatam pushpavarsham. प्रथमायां पंक्तौ विद्यमानाः सर्वेपि शब्दाः अनन्तरं अनुगतम् इत्यनेन सह अन्वयन्ति. अनुगतम इत्युक्ते अनंतरम गतम. This is कर्मणिक्त. Please understand this. Usually you end up in using the word gata in कर्तरि form. रामः गतः कर्तरिक्त अस्ति. परन्तु रामेण विद्यालयः गतः इत्यपि प्रयोगः कर्तुं शक्यते. यथा रामेण पाठः पठितः इत्यत्र पठितः इति कर्मणिक्त अस्ति, तथैव रामेण विद्यालयः गतः इत्यत्र गतः इत्यपि कर्मणिक्त अस्ति. तादृशः क्त प्रत्ययः कर्मणि प्रयोगे अत्र संस्थापितः वर्तते. पुष्पवर्षाणि अनुगतानि इत्युक्ते कश्चन पुष्पाणि अनुगतवान्. Somebody followed the pushpas. So flowers are falling from the sky. These flowers are falling on head of Rama, and somebody was following these flowers along with them. केन पुष्पवर्षम अनुगतम? अलिवृन्दैः. Again, that word is hidden over here in the sandhis. अथमदगुरुपक्षैः लोकपालद्वीपानाम् अनुगतम अलिवृन्दैः. अलिवृन्दैः इत्युक्ते भ्रमराणां समूहैः, भ्रमराणां गणैः. So अलिः इत्युक्ते भ्रमरः, वृन्दः इत्युक्ते गणः. Bunch of bees or bunch of insects, भ्रमरास्. अलीनां वृन्दः अलिवृन्दः, भ्रमरसमूहः. अनेके समूहाः तादृशाः तत्र आसन्. एते भ्रमराः पुष्पाणि अनुगतवन्तः. So the flowers were falling
and there were bees or there were insects which were attracted to these flowers. They were following these flowers. So कीदृशानि पुष्पाणि अलिवृन्दैः अनुगतानि पुष्पाणि, तादृशानि पुष्पाणि पौलस्त्यशत्रोः उपनतमणिबन्धे मूर्ध्नि पेतुः. Now everything that is in the first line talks more about these Brahmaras. Why were these Brahmaras alayaha? Why were they following the flowers? And who are they? How are they being described? So Kidrishaha Alivrundaha, see the imagination. Mada Guru Pakshaha. Pakshaha ityukte wings. Garut Chadaha Patram iti samanarthakaha shabdaha. मद इत्युक्ते मदजलं मदरसः, गजानां मस्तकेभ्यः मदरसः स्रवति. You might ask from where these elephants are coming. Everything is going to be linked together in 2 minutes. So मदः इत्युक्ते मदजलं, गजानां मस्तकेभ्यः मदरसः स्रवति, तेन मदेन गुरु, गुरु इत्युक्ते भारयुक्तः. So this madarasa, this juice that comes out of the heads of the elephant is extremely attractive, and these brahmaras are attracted to it. They sit over there on the heads of those elephants. They drink or they get intoxicated because of that juice. That juice falls on their wings, because of which their wings are extremely heavy, which means they are resistant to fly away. They have their very interested food or mother over there. Why will they fly away somewhere else? So they are sitting over there happily enjoying that mother rasa. All that mother rasa is falling on their wings. These wings have become heavy, loaded because of that mother. Tadrishaha pakshaha yesham santi. These kind of wings the Brahmaras have. अतः मदेन गुरुः मदजलेन भारयुक्ताः पक्षाः यस्य सः मदगुरुपक्षः. मत्तगजानां मस्तकात् यद् मदजलं स्रवति तस्य गन्धेन भ्रमराः तत्र आकर्षिताः भवन्ति. गजानां मस्तके स्थितानां तेषां भ्रमराणां पक्षेषु अपि मदजलं पतति, येन भ्रमराणां पक्षाः भारयुक्ताः भवन्ति. एतादृशाः मदजलेन भारयुक्ताः पक्षाः येषां ते अलयः इत्युक्ते मदगुरुपक्षाः अलयः तेषां समूहः अलिवृन्दाः. एतादृशैः मदगुरुपक्षैः अलिवृन्दैः पुष्पाणि अनुगतानि. So the wings were loaded. They had their most beloved food in front of them. But still those Brahmaras left that food, and with those heavy wings they followed these Pushpani. Kimartham? Surabhi. Pushpanam surabhi. Pushpanam gandhaha. तस्य मदगन्धस्य अपेक्षया बहुमात्रया आकर्षकः आसीत्. अतः मदजलं त्यक्त्वा एते भ्रमराः पुष्पाणि अनुगतवन्तः इति आशयः. And then there is another line over here. It describes this gaja aspect. किं कृत्वा पुष्पाणि अनुगतवन्तः? लोकपालद्वीपानां गण्डभित्तिः विहाय. So there were these gods, Lokapalaha, Indradayah, Ashtadikpalaha, Akashe sthitva yuddham pashyantah asan. So they were in the Akasha, they were sitting on their individual hastis, elephants like Airavata and others. So Dvipa ityukte gajaha, Dantidantavalo hasti, Dvirado nekapo Dvipaha. द्विपः इत्युक्ते गजः, लोकपालद्विपः, अष्टदिक्पालाः, अष्टलोकपालाः, तेषां हस्तिनः. See the imagination. These gods were sitting in the sky on their Airavata and other elephants. तेषां गजानां यः मदः, तेन मदेन आकर्षिताः जाताः ये भ्रमराः, ते भ्रमराः गण्डभित्तिः
भित्तिः विहाय गण्ड इत्युक्ते चीक् कपोलप्रदेशः भित्तिः इत्युक्ते प्रदेशः सो गण्डभित्तिः इत्युक्ते कपोलप्रदेशः तस्य द्वितीया बहुवचनमस्ति गण्डभित्तिः त्यक्त्वा रामरावणयोर्युद्धं द्रष्टुं सर्वेपि लोकपालाः स्वस्वगजान् आरुह्य आकाशे उपस्थिताः आसन् एतेषां गजानां मस्तकेभ्यः यत् मदजलं स्रवत् आसीत् तस्य मदजलस्य गन्धेन भ्रमराः आकर्षिताः आसन् अतः ते भ्रमराः तत्रैव इत्युक्ते गजानां गण्डस्थलस्य समीपे भ्रमन्तः आसन् परन्तु यदा रावणवधात् अनन्तरं सर्वेपि लोकपालाः रामस्य उपरि पुष्पवृष्टिं कृतवन्तः तदा तेषां पुष्पाणां गन्धः मदगन्धस्य अपेक्षया अधिकः आकर्षकः आसीत् अतः पुष्पगन्धैः आकर्षिताः सर्वेपि भ्रमराः गजमदं त्यक्त्वा पुष्पाणि अन्वगच्छन् अन्वयं पश्यामः अथ मदगुरुपक्षैः अलिवृन्दैः try deciphering the meaning as I read specifically because the shloka is pretty big lot of content is loaded over here ath madaguru pakshaihi alivrundaihi लोकपालद्वीपानां गण्डभित्तिः विहाय अनुगतं सुरविमुक्तं सुरभिपुष्पवर्षं पौलस्त्यशत्रोः उपनतमणिबन्धे मूर्ध्नि पपात रावणवधानन्तरम् अष्टभिः लोकपालैः सहिताः सर्वेपि देवाः यस्य राज्याभिषेकः समीपः आगतः आसीत् तादृशस्य रामस्य शिरसि पुष्पवृष्टिम् अकुर्वन् तानि पुष्पाणि इयन्ति सुगन्धीनि आसन् यत् येषां पक्षाः मदजलेन क्लिन्नाः अतश्च भारयुक्ताः जाताः तादृशाः भ्रमराः अपि लोकपालानाम् ऐरावतादीनां गजानां मदयुक्तं सुगन्धिकपोलस्थलं विहाय तानि पुष्पाणि एव अन्वगच्छन् रामरावणयुद्धं द्रष्टुं स्वस्वगजान् अधिरुह्य गगने स्थिताः देवाः रावणवधादनन्तरं पुष्पवृष्टिम् अकुर्वन् गजानां गण्डस्थलेषु मदजल आस्वादनाय चरन्तः भ्रमरसमूहाः देवैः उत्सृष्टं पुष्पवर्षम् अनुजग्मुः भ्रमरानुगतानि पुष्पाणि रामस्य शिरसि निपतितानि तत् रामस्य राज्याभिषेकसमये भविष्यन्तं मणिबन्धं ज्ञापयत् इव आसीत् इति पुस्तके दत्तः अर्थः रघुवंशस्य 12 सर्गस्य 3अधिकशततमः श्लोकः अगेन एनी वॉलंटियर्स फॉर स्पीकिंग द श्लोक यन्ता हरे सपदि संहृतकार्मुकज्य मा पृच्छ्य राघवमनुष्ठितदेव कार्यम् नामाङ्करावणशराङ्कितकेतुयष्टिम् ऊर्ध्वं रथं हरिसहस्रयुजं निनाय उत्तमम् वसन्ततिलका इत्यस्मिन् छन्दसि अयं श्लोकः वर्तते पदच्छेदं पश्यामः यन्ता हरेः सपति संहृतकार्मुकज्यम् आपृच्छ राघवम् अनुष्ठितदेव कार्यम् नामांक रावण शर अंकित केतु यष्टिम one of my favorite samasas throughout this sarga ऊर्ध्वं रथं हरिसहस्रयुजं निनाय अस्य श्लोकस्य अपि लघु आशयः वर्तते मातलिः इन्द्रस्य सारथिः यः इन्द्रस्य रथं स्वीकृत्य रामस्य साहाय्यार्थम् आगतवान् आसीत् इदानीं युद्धं समाप्तं रथस्य प्रयोजनमपि समाप्तम् अतः रथेन सह स्वर्गं प्रतिजगाम इति आशयः अत्र वर्तते पश्यामः क्रमेण निनाय इति अन्तिमः श्लोकस्य शब्दः क्रियापदरूपेण नि धातोः लिट् लकारस्य प्रथमपुरुषैकवचनम् अनयत् इति अर्थः कः निनाय
कर्ता is all the way in the beginning. यन्ता हरेः. अस्मिन् श्लोके हरिः इति द्विवारम् उच्यते. यन्ता हरेः इत्यत्र हरि इति शब्दः अस्ति. हरिसहस्रयुजम् इत्यत्र पुनरेकवारं हरि इति शब्दः अस्ति. प्रथमायां पङ्क्तौ विद्यमानः हरिः इति शब्दः इन्द्रस्य निर्देशं करोति. द्वितीयायां पङ्क्तौ अन्ते विद्यमानः हरि इति शब्दः अश्वस्य निर्देशं करोति. So both of these meanings are there, Indra and Ashwa. Right now we are seeing the first Hari word. यन्ता हरेः इत्युक्ते हरेः सारथिः. हरिः इत्युक्ते इन्द्रः, यन्ता इत्युक्ते सारथिः. नियन्ता प्राजिता यन्ता सूतक्षत्ता च सारथिः इति अमरकोशे निर्देशः अस्ति. हरेः यन्ता निनाय. इन्द्रस्य सारथिः इत्युक्ते मातलिः अनयत्. किं निनाय? रथं निनाय. स्यन्दनम्. इन्द्रस्य सारथी मातलिः रथं स्यन्दनं निनाय. कुत्र निनाय? ऊर्ध्वम्. उपरि निनाय, स्वर्गे निनाय इत्याशयः. इन्द्रेण स्वस्य रथः सारथिना मातलिना सह रामस्य कृते प्रेषितः आसीत्. इदानीं युद्धं समाप्तम्. अतः तं रथं मातलिः पुनः इन्द्रलोकम् अनयत्. कदा अनयत्? सपदि. यन्ता हरेः सपदि. सपदि इति अव्ययमस्ति. सद्यः सपदि तत्क्षणे इति अमरकोशे निर्देशः. तस्मिन्नेव क्षणे विना विलम्बं मातलिः युद्धसमाप्तेः अनन्तरं रथं स्वर्गं प्रति अनयत् इति आशयः. कीदृशः अयं रथः? हरिसहस्रयुजं रथम्. सो हरिसहस्रयुक्. हरिसहस्रयुज इति जकारान्तः शब्दः प्रथमैकवचनं हरिसहस्रयुक्. हरिसहस्रयुक् रथः इत्युक्ते सः रथः यत्र सहस्रम् अश्वाः निबद्धाः आसन्. हरिः इत्युक्ते अश्वः. यथा मया उक्तं, हरिशब्दस्य बहवः अर्थाः सन्ति. अस्मिन् सर्गे अस्माभिः बहुवारं हरि इति शब्दः वानरः इत्यस्मिन् अर्थे दृष्टः. इदानीं यन्ता हरिः इत्यत्र इन्द्रः इत्यस्मिन् अर्थे दृष्टः. अत्र हरिसहस्रयुजम् इत्यत्र अश्वः इत्यस्मिन् अर्थे अयं शब्दः अस्माभिः दृश्यते. हरीणां सहस्रं. हरिसहस्रम् इत्युक्ते thousands of horses. एकसहस्रं हरयः. तादृशं हरिसहस्रं युङ्क्ते. The one who joins the 1,000 horses. हरिसहस्रं युङ्क्ते सः हरिसहस्रयुक् रथः. हरिसहस्रं युङ्क्ते इति हरिसहस्रयुग् क्विप् इति प्रत्ययः अस्ति. हरिसहस्रयुज इति जकारान्तं प्रातिपदिकं. तस्य द्वितीया एकवचनं हरिसहस्रयुजं रथम्. अतः आशयः कः? इन्द्रस्य रथे सहस्रम् अश्वाः आसन्. तादृशं हरिसहस्रयुजं रथं हरेः यन्ता इत्युक्ते इन्द्रस्य सारथिः सपदि अनयत्. निनाय. इतोपि कीदृशः रथः? There is one more word in the द्वितीया एकवचनम्. Always remember this, when you are trying to decipher shlokas, you have to find words in the same vibhakti and you have to match them as visheshana visheshya. So अत्र द्वितीया विभक्तौ कः अन्यः शब्दः? नामाङ्क रावण शराङ्कित केतु यष्टिम्. कीदृशः रथः? Very beautiful समास. नामाङ्क रावण शराङ्कित केतु यष्टिः रथः. Observe the imagination, observe the pratibha over here. Let's go word by word to understand the meaning. नामाङ्क रावण शराः. नामाङ्कः इत्युक्ते नाम्नः अक्षरचिह्नं. नाम इत्युक्ते अभिधानम्. अङ्कः इत्युक्ते अक्षरचिह्नं. The writing of the letters रावण. एतादृशं नामाङ्कम्. एतादृशानि नामाङ्कानि यत्र वर्तन्ते ते नामाङ्काः रावणस्य शराः. रावणस्य बाणेषु, रावणस्य शरेषु रावण इति लिखितमासीत्. तादृशाः रावणस्य शराः. नामाङ्क रावण शराः. तैः शरैः
अंकितः अंकितः इत्युक्ते चिह्नितः when the battle was happening Rama was throwing arrows at Ravana and in reverse the arrows from Ravana were coming on the Rama and they were not hitting Rama but they were hitting the Ratha. So on the Ratha at various places these arrows on which Ravana was written were hitting, and because of these arrows there were lots of marks made on that Ratha. So तादृशः रथः यत्र चिह्नानि आसन् नामाङ्क रावण शराङ्कित अंकित इत्युक्ते चिह्नित येषु पाणिषु रावण इति अक्षराणि लिखितानि आसन् तैः चिह्निता चिह्निता किं केतुयष्टि केतुः इत्युक्ते ध्वजः केतुयष्टिः अत्र लिखितमस्ति केतुः इत्युक्ते ध्वजः यष्टिः इत्युक्ते दण्डः रामस्य इत्युक्ते इन्द्रस्य रथे कश्चन ध्वजः आसीत् तस्य ध्वजस्य यः दण्डः तस्मिन् दण्डे रावणेन प्रक्षिप्ताः बहवः बाणाः आगत्य चिह्नानि अकुर्वन् तादृशः इत्युक्ते अंकितः ध्वजस्तम्भः यत्र वर्तते सः रथः नामांक रावण दिस टी इज टाइपिंग मिस्टेक नामांक रावण शरांकित केतु यष्टि अतः नामांक रावण शरांकिता केतु यष्टिः कीदृशी केतु यष्टिः केतु यष्टिः इत्युक्ते ध्वजस्तम्भः कीदृशः ध्वजस्तम्भः कीदृशी केतु यष्टिः नामांक रावण शरांकिता केतु यष्टिः युद्ध समये रावणेन स्वनामाङ्किताः बहवः बाणाः रामे क्षिप्ताः तेषु केचन बाणाः रथस्य ध्वजदण्डे सम्प्राहरन् तैः बाणैः ध्वजस्य दण्डे चिह्नानि निर्मितानि तादृशः ध्वजदण्डः यत्र वर्तते सः नामाङ्क रावण शराङ्कित केतुयष्टिः रथः तादृशं हरिसहस्रयुजं नामांक रावण शरांकित केतु यष्टिं रथं हरेः यन्ता इत्युक्ते मातलिः सपदि तत्क्षणे ऊर्ध्वम् इत्युक्ते स्वर्गं निनाय अनयत् किं कृत्वा निनाय राघवम् आपृच्छ आपृच्छ इत्युक्ते इदानीम् अनुमतिं स्वीकृत्य किञ्च आमन्त्र्य उभयथा अर्थः अस्ति रथस्य कार्यम् इदानीं समाप्तम् अहं रथं स्वीकृत्य गच्छामि वा इति अनुमतिं स्वीकृत्य राघवम् आपृच्छ तथा च आमन्त्रणं दत्त्वा इति अपि आपृच्छति इति शब्दस्य अर्थः अस्ति भवतः अपि ऑब्जर्व दिस भवतः अपि मुख्यं कार्यम् अधुना समाप्तम् अतः केभ्यश्चन वर्षेभ्यः अनन्तरं भवान् अपि स्वर्गम् आगच्छतु इति निमन्त्रणं ज्ञात्वा सो मातलिः राघवम् आपृच्छ राघवस्य अनुमतिं स्वीकृत्य तथा च स्वर्गागमनस्य निमन्त्रणं तस्मै दत्त्वा रथम् ऊर्ध्वं निनाय इति आशयः and the remaining words in the shloka samhrita karmukarjam and anusthita deva karyam etau dvau shabdau राघवस्य विशेषण रूपेण प्रयुक्तौ स्तः सो कीदृशः राघवः कीदृशं राघवम् आपृच्छ हरेः यन्ता रथं स्वर्गं निनाय अनुष्ठितदेव कार्यम let's understand this two visheshanas one is अनुष्ठितदेव कार्यम second is samhruta karmukarjam क्रमेण पश्यामः अनुष्ठितदेव कार्यम इत्युक्ते देवानां प्रियं यद् कार्यं रावणवधः येन सम्पन्नः कृतः अस्ति तादृशं राघवम् आपृच्छ अनुष्ठितम् इत्युक्ते सम्पन्नम् उचितविधानेन कृतं देवकार्यम् इत्युक्ते देवानां कार्यम् अनुष्ठितं देवकार्यं बहुव्रीहि समासः येन सह राघवः सः राघवः येन देवानां कृते इष्टं कार्यं सम्यक् रूपेण सम्पन्नं कृतम् अस्ति तादृशं राघवम् आपृच्छ मातलिः स्वर्गं गतवान् सो अनुष्ठितदेवकार्यं राघवम् इतोपि कीदृशं राघवम् संहृत कार्मुकज्जम just see the imagination power
samhrut ityukte paravrittam, sanksziptam, withdrawn. So now the yuddha is over. Now the dhanuhu is no more required. Therefore, Rama has untied that particular string, rajjuhu, cord of dhanu. So usually the cord of dhanu gets tied on the dhanu only when there is battle. In all other times, the cord is removed and the dhanu is kept as it is. So now the battle is over. Ataha karmuka ityukte dhanuhu, jya ityukte rajjuhu, dhanushah rajjuhu येन संहृता येन परावृत्ता अपनिता निष्कासिता अस्ति. संहृतम इत्युक्ते संक्षिप्तम, कार्मुकम इत्युक्ते धनुः, जा इत्युक्ते धनुषः रज्जुः, मोर्वी शिञ्जिनी इति समानार्थकाः शब्दाः. तस्य कार्मुकस्य जा कार्मुकज्या, संहृता कार्मुकज्या येन सह, सह रामः येन धनुषः रज्जुः निष्कासिता अस्ति. किमर्थं? युद्धं समाप्तम्. रावणस्य मृत्योः पश्चात् युद्धं समाप्तम्. अतः रामेण स्वस्य धनुषः ज्या निष्कासिता आसीत्. तादृशं रामम् आपृच्छ. अतः संहृतकार्मुकज्यं तथा च अनुष्ठितदेव कार्यं राघवम् आपृच्छ. हरेः यन्ता रथं निनाय इति आशयः वर्तते. अन्वयं पश्यामः. हरेः यन्ता संहृतकार्मुकज्यम् अनुष्ठितदेवकार्यं राघवम् आपृच्छ. नामाङ्करावणशराङ्कितकेतुयष्टिं हरिसहस्रयुजं रथं सपदि ऊर्ध्वं निनाय. अर्थः, येन युद्धसमाप्तेः अनन्तरं धनुषः रज्जुः निष्कासिता आसीत्, तथा च येन देवानां कार्यं समर्थरूपेण सम्पादितम् आसीत्, तादृशस्य रामस्य अनुज्ञां गृहीत्वा तथा च तस्मै स्वर्गागमनस्य आमन्त्रणं दत्त्वा इन्द्रस्य सारथिः मातलिः. इदानीं रथस्य वर्णनं. यस्मिन् रथे रावणस्य नामाक्षरैः अन्विताः बाणाः ध्वजस्य दण्डे चिह्नानि कृतवन्तः आसन्, तथा च येन सह सहस्रम् अश्वाः युक्ताः आसन्, तादृशं रथं स्वीकृत्य स्वर्गं प्रति जगाम. A single shloka loaded with so many things. पुस्तके तु एकवाक्येन एव अर्थः दत्तः अस्ति. इन्द्रसारथिः मातलिः रावणवधेन कृतकृत्यं रामम् आमन्त्र्य रथं स्वर्गं नीतवान् इति. For your exam, these last three shlokas, usually they have never been asked in any of the previous papers. They usually ask the simple Anushtup Chanda shlokas. So I don't think they will ask these shlokas anytime this year also. But we don't know, and it's always good to learn irrespective of whether they are useful for exam. So ayam pustake dattah arthah. रघुवंशस्य 12 सर्गस्य 4अधिकशततमः अन्तिमश्च श्लोकः. Anybody wants to sing? रघुपतिरपि जातवेदो विशुद्धां प्रगृह्य प्रियसुहृदि विभीषणे सङ्गमय्य श्रियं वैरिणः रविसुतसहितेन तेनानुयातस्य सौमित्रिणा भुजविजितविमानरत्नाधिरूढः प्रतस्थे पुरीम्. उत्तमम्. अयं श्लोकः नाराचः इत्यस्मिन् वृत्ते छन्दसि वर्तते. So not a very well known, I mean Malini and Vasanta Tilaka were pretty well known chandas. Naracha, in the entire Raghuvamsha, only one shloka is there in this Naracha Vrutta, and that's at the end of the 12th sarga. कः अस्य श्लोकस्य आशयः? सरलः अस्ति. पुरीं प्रतस्थे रामः इदानीं पुष्पकविमानम् आरुह्य अयोध्यां प्रति गमनं प्रारभत इति अत्र अयं सर्गः समाप्यते. Then in the next sarga, entire pravas varnana is there. So towards the end of the 13th sarga, Rama reaches Ayodhya. So throughout the next sarga, it's worth reading actually.
throughout the next sarga, entire Pravasa Varnam, what he sees from the sky, and he recollects his old memories with Sita and without Sita by looking at different parts of the land. Iti sarvam varnanam tatra kritam asti. Tasya iyam पीठिका इदानीं रामः परिवारेण सह विभीषणेन सह सुग्रीवेण सह अन्यैः अपि वानरैः सह विमानेन आकाशमार्गेण अयोध्यां प्रति गमनं प्रारभत इति अत्र आशयः अस्ति. पदच्छेदं पश्यामः. रघुपतिः अपि जातवेदो विशुद्धां प्रगृह्य प्रियां प्रियसुहृदि विभीषणे संगमय्य श्रियं वैरिणः रविसुतसहितेन तेन अनुयातः ससौमित्रिणा भुजविजितविमानरत्न अधिरूढः प्रतस्थे पुरीम्. This is quite simple shloka as compared to the remaining two. You might be able to decipher meaning of most of the words over here. Pashyamaha kim mukhyam vakyam raghupatihi api purim pratasthe. Ramaha api ayodhyam prati gamanam prarabhat. Raghupatihi Ramaha api पूर्वस्मिन् श्लोके अस्माभिः दृष्टं मातलिः स्वर्गं गतः. इदानीं केवलं मातलिः एव न, रामः अपि गतः इति आशयः. पुरी इत्युक्ते अयोध्या नगरी. प्रतस्थे प्र उपसर्गपूर्वकः स्था इति धातुः अस्ति. तस्य लिट् लकारस्य प्रथमपुरुषैकवचनम् आत्मनेपदे अयं प्रयोगः विद्यते. प्रस्थानं कृतवान्, निर्गतवान् इति आशयः. रघुपतिः पुरीं प्रतस्थे. कीदृशः रघुपतिः? What are the words in the प्रथमा विभक्ति? अनुयातः इति एकः शब्दः अस्ति. भुजविजितविमानरत्नाधिरूढः इति अपरः शब्दः अस्ति. पश्यामः. भुजविजितविमानरत्नाधिरूढः. भुज इत्युक्ते बाहुः, विजित इत्युक्ते जित. युद्धे भुजाभ्यां विजितः. He fought and he won. What did he win? विमानम्. इदानीं रावणः मृतः, अतः रावणस्य यत्किमपि आसीत् तत्सर्वं रामस्य अभवत्. रावणस्य समीपे पुष्पकम् इत्याख्यम् एकं विमानम् आसीत्. तद् विमानम् इदानीं रामेण जितम्, रावणस्य उपरि विजयं प्राप्य स्वीकृतम्. अतः भुजविजितं च इदं विमानम्. भुजविजितविमानं, स्वबलेन रावणाद् जितं विमानं. कीदृशं? रत्नम् इव. भुजविजितविमानं रत्नम् इव. उपमान उत्तरपद कर्मधारय समासः अस्ति. पुरुषः व्याघ्रः इव and so on. So भुजविजित, typing mistake. भुजविजितविमानं रत्नम् इव. भुजविजितविमानरत्नं तम् अधिरूढः. तस्य उपरि आरोहणं यः कृतवान् सः. भुजविजितविमानरत्नम् अधिरूढः. भुजविजितविमानरत्नाधिरूढः स्वस्य भुजाभ्यां पराक्रमं कृत्वा रावणं जित्वा तस्य पुष्पकम् इत्याख्यं रत्नसदृशं विमानं स्वीकृत्य तत्र उपस्थितः रामः पुरीं प्रतस्थे. भुजविजितविमानरत्नाधिरूढः रघुपतिः अपि पुरीं प्रतस्थे. इतोपि कीदृशः रघुपतिः? तेन अनुयातः. Here is a second word. तेन अनुयातः. तेन इत्युक्ते विभीषणेन. प्रथमायां पङ्क्तौ विभीषणे इति निर्देशः अस्ति. विभीषणाय सः राज्यं दत्तवान्. लङ्कायाः राज्यं विभीषणाय दत्तवान्. अस्माभिः अग्रे द्रक्ष्यते. तेन विभीषणेन सह. अतः रामेण सह विभीषणः अपि अयोध्याम् आगतः. तेन विभीषणेन अनुयातः. अनुयातः इत्युक्ते अनुगतः. पुनरेकवारं कर्मणिक्त प्रत्ययः अस्ति. रामः अग्रे गतः, तं विभीषणः अनुसृतवान्. अतः तेन इत्युक्ते विभीषणेन अनुयातः रामः पुरीं प्रतस्थे. इदानीं विभीषणस्य विशेषणं. तृतीयायां के शब्दाः वर्तन्ते? तेन इत्युक्ते विभीषणेन, रविसुतसहितेन ससौमित्रिणा. तृतीयायां शब्दद्वयं, द्वौ अपि शब्दौ
तेन इत्युक्ते विभीषणेन इत्यस्य विशेषणरूपेण प्रयुज्यते। कीदृशेन विभीषणेन? ससौमित्रिणा विभीषणेन। ससौमित्रिणा इत्युक्ते सौमित्रिणा सह यः विद्यमानः तेन। सौमित्रिः इत्युक्ते लक्ष्मणः। विभीषणः कीदृशः आसीत्? लक्ष्मणेन सह विद्यमानः आसीत्। कः अर्थः? रामं के अनुगतवन्तः इति अत्र कालिदासेन वर्णनं कृतमस्ति। विभीषणः तथा च तेन सह लक्ष्मणः अपि रामम् अनुगतः। Instead of saying विभीषणः रामम् अनुगतः, लक्ष्मणः अपि रामम् अनुगतः, कालिदासेन कथम् अत्र वर्णनं कृतमस्ति? लक्ष्मणेन सह विद्यमानः विभीषणः रामम् अनुगतः। अतः ससौमित्रिणा विभीषणेन अनुयातः रामः। विभीषणः लक्ष्मणेन सह रामम् अनुगतवान्, लक्ष्मणः अपि रामम् अनुगतवान्, विभीषणः अपि रामम् अनुगतवान् इति आशयः। इतोपि कीदृशः विभीषणः? रविसुतसहितः। Yet another Visheshana tells yet another person who is accompanying Vibhishana for following Rama. Ravihi ityukte Suryaha. Ironically, I think Kalidasa should have used the word Hari over here. Hari also means Surya, and that would have elevated the beauty, because in the previous shloka he uses Hari 2 times in 2 different meanings. Now he could have used Hari, it won't break the chanda. So Hari Sutta Sahitena Tena. But he uses the word Ravi. So Ravi Sutta Sahitena, Ravi ityukte Suryaha, Sutaha ityukte Putraha. Su must be Rasva. If you do a Dirgha Su, it is Sarathi. If you do a Rasva Su, it is Putraha. So Ravi Sutaha, Sutaha ityukte Putraha, Ravehe Sutaha, Ravi Sutaha, Surya Putraha, Sugrivaha. Sugrivaha, Surya Putraha Asit. Ataha Ravi Sutena, Punarekvaram, this is typing mistake, Su must be Rasva. Ravi Sutena Sahitaha, Ravi Sutta Sahitaha, Idam api Vibhishanasya Visheshanam. Ataha, instead of saying Sugrivaha Anugataha, Lakshmanaha Anugataha, Vibhishanaha Anugataha, कालिदासेन कथम उक्तम् अस्ति? विभीषणः अनुगतः। विभीषणः केन सहितः? रविसुतेन सहितः तथा च लक्ष्मणेन सहितः। अतः विभीषणः सुग्रीवेण सह रामम् अनुगतवान्, सुग्रीवः रामम् अनुगतवान्, विभीषणः अपि रामम् अनुगतवान् इति आशयः। अत्र सुग्रीवः इत्यनेन अन्येपि वानराः हनुमान् इत्यादयः सूच्यन्ते। अतः सुग्रीवेण अन्यैः अपि वानरैः सह लक्ष्मणेन च अनुगतः रामः अयोध्यां प्रत्यागतवान्। एते सर्वे अपि रामेण सह अयोध्यां गतवन्तः इति आशयः। इदानीं रामस्य विषये किञ्चित् उच्यते। रघुपतिः किं कृत्वा अयोध्यां प्रतस्थे? So everything in the shloka that is remaining tells more about Raghupatihi. किं कृत्वा अयोध्यां प्रतस्थे? प्रथमं जातवेदो विशुद्धां प्रियां प्रगृह्य, तथा च द्वितीयं वैरिणः श्रियं विभीषणे संगमय्य. He accepted Sita, who had proved herself by doing Agni Pariksha, and he coronated Vibhishana on the thorn of Lanka. इति कार्यद्वयं कृत्वा सः अयोध्यां प्रति निर्गतवान् इति आशयः अस्ति। क्रमेण पश्यामः। प्रथमं किं कृत्वा अयोध्यां प्रतस्थे? जातवेदो विशुद्धां प्रियां प्रगृह्य। प्रियाम् इत्युक्ते सीतां, प्रगृह्य इत्युक्ते स्वीकृत्य, जातवेदो विशुद्धां। जातवेदस् इति सकारान्त पुल्लिंग प्रातिपदिकम्। चंद्रमस इति सदृशं, चंद्रमाः चंद्रमसौ चंद्रमसः, जातवेदाः जातवेदसौ जातवेदसः। जातवेदाः इति प्रथमा एकवचनम्, अग्निः इति आशयः। जातवेदस् प्लस विशुद्धा, सकारस्य रेफम् उत्वं गुणः, जातवेदो विशुद्धा। जातवेदाः इत्युक्ते अग्निः, तेन जातवेदसा इत्युक्ते अग्निना विशुद्धा, शुद्धं कृता, तेन संशोधिता इति आशयः। सीता अग्निपरीक्षां दत्तवती,
अग्निपरीक्षया च सा शुद्धा जाता, अशुद्धा आसीत् इति आशयः नास्ति, परन्तु शुद्धा जाता इति निर्देशः क्रियते। तादृशीं सीतां स्वीकृत्य रामः अयोध्यां प्रति निर्गतवान्। अतः जातवेदो विशुद्धां प्रियां प्रगृह्य इति प्रथमं कार्यम् अत्र वर्णितम् अस्ति। इतोपि किं कृत्वा? प्रियसुहृदि विभीषणे वैरिणः श्रियः संगमय्य। प्रियः, अभीष्टः, हृद्यः, सुहृद् इत्युक्ते मित्रं, सखा। समासः अस्ति प्रियश्च सौ सुहृच्च कर्मधारयः। प्रियसुहृद्, प्रियः मित्रः, तस्मिन् तत्र प्रियसुहृदि विभीषणे वैरिणः, वैरी इत्युक्ते शत्रुः, तस्य शत्रोः वैरः अस्य अस्ति, नो चेत् वैरः अस्मिन् अस्ति, सः वैरी इन् प्रत्ययान्त शब्दः, तस्य वैरिणः इत्युक्ते रावणस्य श्रियं संगमय्य। श्रियम् इत्युक्ते सम्पत्तिं, राजलक्ष्मीं। श्री इति प्रातिपदिकं, पूर्वस्मिन्नपि एकस्मिन् श्लोके जयश्री इति शब्दः अस्माभिः दृष्टः आसीत्। श्रीः इत्युक्ते सम्पत्तिः, तस्य द्वितीयैकवचनं श्रियं, सम्पत्तिं संगमय्य इत्युक्ते संस्थाप्य, संयोज्य, णिजन्तस्य ल्यबन्तमस्ति। सो संगच्छते इत्युक्ते मिलति, संगमयति इत्युक्ते अन्येन सह मेलयति। सो रामा मेड द यूनियन ऑफ श्री विद विभीषण, अतः संगमय्य णिजन्तः प्रयोगः अस्ति। संगमय्य रामः विभीषणे श्रियं समगमयत्, he made the Rajalakshmi unite with Vibhishana. रामः विभीषणाय लङ्कायाः स्वामित्वं दत्तवान् इति आशयः। तादृशं कृत्वा इत्युक्ते विभीषणाय लङ्कायाः अधिपत्यं दत्त्वा रामः अयोध्यां निर्गतवान्, पुरीं गतवान् इति आशयः। अन्वयं पश्यामः। रघुपतिः अपि जातवेदो विशुद्धां प्रियां प्रगृह्य प्रियसुहृदि विभीषणे वैरिणः श्रियं संगमय्य च ससौमित्रिणा रविसुतसहितेन तेन अनुयातः भुजविजितविमानरत्नाधिरूढः सन् पुरीं प्रतस्थे। मातलेः गमनादनन्तरं रामः अपि अग्निपरीक्षामुत्तीर्णां सीतां स्वीकृत्य तथा च प्रियमित्राय विभीषणाय लङ्कायाः स्वामित्वं प्रदाय विभीषणेन लक्ष्मणेन सुग्रीवेण च सह अन्यैः अपि वानरैः इत्यपि वक्तुं शक्यते रावणात् स्वबाहुबलेन प्राप्तं रत्नसदृशं विमानम् आरुह्य अयोध्यां प्रति निर्गमनं प्रारभत। रघूत्तमः श्रीरामः सर्वेषां समक्षम् अग्निपरीक्षितां सीतां प्रतिगृह्य विभीषणं लङ्काराज्ये अभिषिच्य तेन सुग्रीवादिभिश्च अनुगम्यमानः सन् लक्ष्मणेन सह युद्धजितं विमानरत्नं पुष्पकम् अधिरुह्य अयोध्यापुरीं प्रस्थितः इति पुस्तके दत्तः अर्थः। अत्रैव रघुवंशस्य 12 सर्गस्य सर्वेऽपि श्लोकाः अस्माभिः विस्तरेण अधीताः इति श्रीरघुवंशे महाकाव्ये कविश्री कालिदासकृतौ रावणवधः नाम 12 सर्गः। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ।